ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र भुवादिप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 11 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे तत्र सर्वादौ वयं पठितवन्तः विदज्ञाने इति धातोः विशेषं। तत्र विदां कुर्वन्त्वित्यन्यतरस्याम् इति सूत्रं पठित्वा ततः परं तनादिक्रियभ्य उः इति सूत्रम् अस्माभिः पठितं। तत्र विदां कुर्वन्त्वित्यन्यतरस्याम् इति गतपाठे सूत्रं पठितं, विगतपाठे सूत्रं पठितं। तनादिक्रियभ्य उः इति तु गतपाठे पठितं। तस्य अर्थः च दृष्टः। तनादेः क्रियश्च उप्रत्ययः स्यात्, शपोपवादः इत्युक्तम्। तनादित्वादेव सिद्धेन कृ धातुः तानादिकः खलु, अतः तत्र उक्तं गणकार्यस्य अनित्यत्वे लिङ्गं किं क्रियग्रहणं। सूत्रे क्रियग्रहणं गणकार्यस्य अनित्यत्वं ज्ञापयति इति। तेन न विश्वसेद् अविश्वस्तम् इत्यादयः प्रयोगाः सिद्ध्यन्ति। तत्र शपः लुक् न भवति, श्वसेत् इत्यत्र। ततः अत उत्सारवधातुके इति सूत्रम् अस्माभिः पठितम्। उप्रत्ययान्तस्य क्रियः अकारस्य उत्स्यात् सार्वधातुके क्ङिति तस्य अर्थः दृष्टः। उदिति तपरत्वसामर्थ्यान्न गुणः इति तत्र सिद्धान्तः पठितः। विदां कुरुतात् विदां कुरुताम् इत्यादीनि च रूपाणि तत्र साधितानि। ततश्च दश्च इति सूत्रं पठितं। धातोर्दान्तस्य पदस्य सिपिपरे रुर्वा स्यात् इति अस्य अर्थः अस्माभिः दृष्टः। अवेः अवेत् इत्यादीनि सर्वाणि अपि रूपाणि साधितानि। ततः परम् असभुवि इति धातुः अस्माभिः पठितः, पठ्यमानश्च वर्तते। अत्र अस्ति स्तः सन्ति इत्यादीनि रूपाणि साधितानि। स्तः सन्ति इत्यनयोः रूपसाधनाय श्नसोरल्लोपः इति सूत्रं पठितं। तत्र श्नस्य अस्तेश्च अकारस्य लोपः स्यात् सार्वधातुके ङिति इति अर्थः दृष्टः। स्तः सन्ति इति रूपद्वयं साधितम्। एवमेव असि स्तः स्तः अस्मि स्वः स्मः इत्यादिषु अपि प्रयोगेषु विशेषः दृष्टः। लिटि तावत् अथवा आर्धधातुके लकारे तावत् अस्तेर्भूः इति सूत्रं पठितं। बभूव, भविता, भविष्यति इत्यादीनि रूपाणि साधितानि। ततः घ्वसोरेद्धावभ्यासलोपश्च इति तत्र सूत्रम् इदमपि अस्माभिः पठितम्। अस्य सूत्रस्य अर्थस्तत्र अस्माभिः दृष्टः। घोः अस्तेश्च एत्वं स्यात् हौ परे अभ्यासलोपश्च इति। तत्र आभीयत्वेन एत्वस्य असिद्धत्वात् हेर्थिः इति अस्य
नाम सिद्धान्तः अत्र कश्चन पठितः। श्नसोरल्लोपः इति अल्लोपः भवति इत्युक्तम्। एधि इति च रूपम् अस्माभिः तत्र साधितं। ततः तत्र तातङ् पक्षे एत्वं न इत्युक्तं। तातङः पक्षे एत्वं न भवति इति। परेण तातङः बाधात् सकृतगतौ विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति न्यायात् स्तात् स्तं स्त इति इमानि रूपाणि लोटि दृष्टानि मध्यमपुरुषे। असानि असाव असाम इति च उत्तमपुरुषे दृष्टानि। ततः तत्र लङि कश्चन विशेषः पठितः। तत्र उक्तम् अस्तिसिजः, अस्तिसिजो प्रकृते इति ईट् आसीत् यथा आतीत् इति रूपम् अतसातत्यगमने इति धातोः खलु साधितं, तद्वत् आसीत् इति रूपम् अस्माभिः अत्र साधितं। ततश्च तत्र गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। ननु कृते तातङि तस्य स्थानिवत्वेन हित्वात् तस्मिन् परे घसोरेद्धाविभ्यासलोपश्च इति एत्वं कुतः न इत्यत आह। सकृतगतौ विप्रतिषेधे यद्बाधितं तद्बाधितमेव। सकृत एकवारं गतौ प्रवृत्तौ विप्रतिषेधे विरोधे सति यद्बाधितं तद्बाधितमेव भवति, न तु पुनः प्रवर्तते इति तदर्थः। लङस्तिपि विशेषमाह अस्तिसिजो वृत्ते इकारलोपे आटिवृद्धौ अस्तिसिजः इति इडागमः इत्यर्थः। एतावत्पर्यन्तः च व्याख्यायाः भागः अस्माभिः पठितः इति। तत्र 11 पाठः अदादिप्रकरणस्य प्रवृत्तः। अधुना तावत् अदादिप्रकरणस्यास्य अस्माकं क्रमे 12 पाठः तत्र आरब्धो भवति। अस्मिन् 12 पाठे वयं व्याख्यानम् आदाय अग्रे सरामः। तत्र उच्यते, क्षन्तव्यः, ननु तसादौ ङिति परत्वात् आडागमात् प्राक् श्नसोरल्लोपः इति अल्लोपे सति अजादित्वाभावात् कथमाट् एवं खलु इत्यत आह। नाम एषः कश्चन पक्षः अत्र उपस्थापितः। परत्वात् आडागमात् प्राक् श्नसोरल्लोपः इति अल्लोपे, नाम अल्लोपः भवति तरः, तथा चेत् अजादित्वमेव न लभ्यते धातोः वा न वा। अजादित्वमेव नास्ति यदि, अस् धातोः अजादित्वमेव गतं यदि, तर्हि आडागमः तु न भविष्यति, अडागमः भविष्यति। कथमाडित्यत आह किमाह। श्नसोरल्लोपस्य आभीयत्वेन इति मूले उक्तं खलु, श्नसोरल्लोपस्य आभीयत्वेन असिद्धत्वादाट्। का व्यवस्था तत्र? असिद्धवदत्राभात् इति व्यवस्था। सा च व्यवस्था अस्माभिः पूर्वं विस्तरेण पठिता अस्ति। सम्यक्। आस्ताम् आस्ताम् इति प्रथमपुरुषस्य द्विवचने भवति प्रयोगः। कथिति अत्र कृते आडागमे तस्य लोपनिवृत्त्यर्थं श्नसोरल्लोपः इति तपरकरणम् अल्लोपः इति। कृते आडागमे तस्य लोपनिवृत्त्यर्थं, नाम आटः लोपः न भवतु तदर्थम् अल्लोपः इत्युक्तम्। कथयति वस्तुतस्तु न आटः लोपः कथं प्राप्तः भवति, श्नसोरल्लोपः, श्नसोः अल्लोपः।
आडागमः कृतः खलु। आट् आगमः अस्ति, टित्वात् आगमत्वेन आगत्य तिष्ठति। तर्हि यदागमन्यायेन अस्धातोः एव अवयवभूतः आट् यः वर्तते तस्य आ इत्येतस्यापि लोपः स्यात् यदि अल्लोपः इति नोच्येत। तपरकरणसामर्थ्यात् तु दीर्घस्य आड्रूपस्य आ इत्येतस्य लोपः न भवति इति भावः। अग्रे कञ्चन विशेषं कथयन्नस्ति व्याख्यातः। वस्तुतस्तु आटः आभीयत्वेन असिद्धत्वादेव लोपो न भवति इति श्नसोरल्लोपः इति तपरकरणं व्यर्थमिति भाष्ये स्पष्टं। भाष्यकारेण तपरकरणम् अत्र प्रत्याख्यातं वर्तते इति कथयति व्याख्याता। विस्तरार्थं तु अस्माभिः भाष्यमपि द्रष्टव्यं। सम्यक्। आसन् इति प्रथमपुरुषस्य बहुवचने लङि आसन् इति प्रयोगः। सम्यक्। तदेव आडागमादिकं सर्वं पूर्वदेव। ततः व्याख्याता कथयति आसीः आस्तम् आस्ता आसम् आस्व आस्म इति इमानि रूपाणि लङ्लकारे भवन्ति। विधिलिङ्ग्याः स्यादिति मूले उक्तं स्यात् कथयति स्यातां स्युरित्यादि व्याख्याता। अन्य मध्यमपुरुषे कथं स्याः स्यातं स्यात, उत्तमपुरुषे स्यां स्याव स्याम इति इमानि रूपाणि भवन्ति। सम्यक्। अग्रे कथयति आशिर्लिङ्गि आर्धधातुकत्वात् भूभावं मत्वाः भूयात् इति। भूयात् भूयास्तां भूयासुः भूयाः भूयास्तं भूयास्ता भूयासं भूयास्व भूयास्म येषु रूपेषु विशेषः नास्ति, यतोहि अस्माभिः पूर्वं भूधातोः पठनसमये इमानि रूपाणि पठितानि। सम्यक्। ततः लुङ्लकारः भवति अग्रे। कथयति लुङि तु सिचि भूभावे गातिस्थः गुहाभूभ्यः सिचः परस्मैपदेषु इति सिचो लुकं मत्वा आह अभूदिति। एवं खलु। अतः अभूत् अभूताम् अभूवन् अभूः अभूतम् अभूत अभूवम् अभूव अभूम इति इमानि रूपाणि। ततः कथयति तत्र अस्ति सिचो प्रयुक्तेति ईडागमम् आशङ्क्याः सिचोऽस्त्येश्चेति। सिचोऽस्त्येश्चेति विद्यमानत्वेन विशेषणात् ईण् नाम ईडागमः न अयञ्च विशेषः अस्माभिः अस्ति सिचो प्रयुक्तेति सूत्रपठनसन्दर्भे विस्तरेण पठितः। व्याख्याता कथयति इह भूभावे सति अस्तेः अश्रूयमाणत्वात् ईण् नेति भावः नाम ईडागमः न भवति इति भावः। यत् भू इति आदेशः जातः, अस्रूपः अयं धातुः नास्ति, अतः ईडागमः अत्र नैव शङ्क्यः इति भावः। एवं खलु। इति लुङ्लकारः। लृङ्लकारे अत्रापि आर्धधातुकपरगत्वं भवति, अतः अस्तेर्भूः इति भवत्येव। अतः अभविष्यत् अभविष्यताम् अभविष्यन् अभविष्यः अभविष्यतम् अभविष्यत अभविष्यम् अभविष्याव अभविष्याम इति इमानि रूपाणि अत्र भवन्ति। सम्यक्। अग्रे किञ्चन सूत्रं षत्वप्रकरणस्थं पठ्यमानं वर्तते। तत् सूत्रम् अधुना पश्यामः। तत्र सूत्रम् इत्थमस्ति। व्याख्याता इङ्गितं करोति उपसर्गप्रादुर्भ्यां। तत्र मूले सूत्रं पश्यामश्चेत् उपसर्गप्रादुर्भ्याम् अस्तिर्यच्परः इति एवं भवति सूत्रमिदं। सम्यक्। व्याख्याता कथयति उपसर्गः प्रादुस् अनयोर्द्वन्द्वः। उपसर्गश्च प्रादुस च। उपसर्ग प्रादुषौ
उपसर्गप्रादुर्भ्यां ताभ्याम् उपसर्गप्रादुर्भ्यां पञ्चमी विभक्तेः द्विवचनान्तम् इदं पदं भवति। ततः अस्तिर्यच् परः, द्वितीयं पदम् अस्तिः इति भवति। प्रथमान्तमिदं पदं भवति। यच् परः कथं विग्रहः? यच् परः इत्येतस्य चेत् यच अच् च तौ यचौ खलु। यचौ परौ यस्मात् सः यच् परः। इतरेतरयोगद्वन्द्वगर्भबहुव्रीहिसमासः अत्र भवति। एवं किल। अस्तु, विग्रहः कृतः। व्याख्याता कथयति इण्कोरित्यधिकृतम्। इण्कोः इति अधिकारः अत्र लभ्यते। कथयति तत्र इणः इति उपसर्गेण सम्बध्यते। एवं खलु। न तु प्रादुसि। ततः परस्य अस्तेः सस्य इणः परत्वासम्भवात्। सम्यक्। अतः उपसर्गेण एव इणः इत्यस्य सम्बन्धः वर्तते। कारणम् उक्तम्। कोरित्यपि कथयति असम्भवान् न सम्बध्यते। अस्तिरिति षष्ठ्यर्थे प्रथमा। व्यत्ययद्वारा एतादृशी व्यवस्था ज्ञातव्या भवति। प्रथमा अस्ति प्रथमा, परन्तु अर्थः षष्ठ्याः। कथं? व्यत्ययो बहुलम्। अग्रे कथयति सहेः साढः सः इत्यतः सः इति षष्ठ्यन्तम् अनुवर्तते। सम्यक्। मूर्धन्यः इत्यधिकृतं। य अच् अनयोर्द्वन्द्वः स च पूर्वमुक्तः एव। यचौ परौ यस्मादिति विग्रहः। अयं विग्रहोऽपि उक्तः। यकारे अकारे च परे इति लभ्यते। तदाह उपसर्गेण इति सूत्रस्य अर्थः अधुना द्रष्टव्यः अस्माभिः। किमुच्यते? उपसर्गेण नाम कोऽर्थः? उपसर्गस्थात् इणः इत्यर्थः। कस्य? उपसर्गेण इत्येतस्य। नाम उपसर्गे विद्यमानः यः इण्, समासः अस्ति। उपसर्गस्य इण् अथवा उपसर्गस्थः इण् उपसर्गेण, ततः उपसर्गेण। यथा कण्ठे स्थः कालः, कण्ठे कालः, परन्तु तत्र अलुप्रसङ्गः नास्ति। उपसर्गेण प्रादुसश्च परस्य, नाम उपसर्गे विद्यमानः यदि इण् अथवा प्रादुस् एतस्माच्च परतः अस्तेः सस्य शः, परस्य व्याख्याता कथयति परस्येति कथयति अस्तेः सस्य विशेषणमिदं न त्वस्तेः। तेन प्रादुरासीदित्यत्र न षत्वं। यकारपरकत्वे अस्तु अग्रे उदाहरणचर्चा अस्ति। मूलसूत्रार्थं पुनः पश्यामः। उपसर्गेण उपसर्ग इणः प्रादुसश्च परस्य अस्तेः सस्य शः स्यात्। यकारे अचि च परे। सम्यक् इति सूत्रस्य अर्थो भवति। तदाह उपसर्गेण इति इदमुक्तम्। व्याख्याता कथयति यकारपरकत्वे उदाहरति। निष्यात् प्रादुष्यादिति कथयति। प्रादुस् निष्यादित्यत्र तु अस्ति खलु नि इति उपसर्गः, तस्य इण् वर्तते। अतः परतः अस्तेः यः सकारः तस्य सकारस्य षत्वं भवति। तावदेव। एवं खलु। अग्रे कथयति प्रादुस् इति सान्तम् अव्ययम्। एतद् सकारान्तम् अव्ययं भवति। किं? प्रादुसु इति। प्रादुष्यात्
कथयति सस्यषत्वे पुनः सस्यष्टुत्वेन शः प्रादुष्यात् इति भवति। सस्यषत्वं सकारस्य षत्वं भवति, ततः तस्य पूर्वस्य कथयति पूर्वस्य सस्यष्टुत्वेन शः खलु, परन्तु मूले तत्र विसर्गः दृश्यते, प्रादुष्यात् एवं खलु। यतोहि यः विसर्गः वर्तते सः विसर्गः इणप्रत्याहारस्थः खलु, अतः इणातेन भाव्यम् एवं खलु। व्याख्याता कथयति अग्रे, शान्तत्वे तु प्रादुर्भ्यां ऋत्वनिर्देशो नोपपद्यते इति। यदि शान्तत्वमस्य स्यात् तदा सकारान्तमेव इदम् अव्ययं वर्तते, तर्हि अत्र किं कर्तव्यं? सकारः यः वर्तते स विसर्गः कर्तव्यः। विसर्गः इणप्रत्याहारे भवति, ततः परस्य सकारस्य षत्वं विधेयं। पुनः विसर्गस्य सत्त्वविकल्पः अत्र द्रष्टव्यः। सत्त्वपक्षे पुनः पूर्वसकारस्य षत्वम् इति विवक्षा स्यात् व्याख्यातुः इति अहं चिन्तयामि। सम्यक्। अग्रे कथयति पचवर्गत्वे उदाहरति निषन्ति एवं खलु, प्रादुष्यन्ति वा न? अचपरकत्वं कथं लभ्यते? निषन्ति सूत्रार्थः कः? उपसर्ग इणः प्रादुसश्च परस्य अस्तेः सस्यशः स्यात् यकारे अचिच परे। नाम तस्मात् सकारात् परतः यकारः स्यात् अथवा अच् वा स्यात्। तर्हि निसन्ति इत्यत्र सकारात् परतः अच् अस्ति खलु, अतः तस्य सकारस्य षकारः भवति निषन्ति। प्रादुष्यन्ति अत्रापि इणः परतः यः सकारः प्रादुस्सन्ति इत्यवस्थायां तस्मात् परतः अच् अस्ति खलु, अतः षत्वं भवति। प्रादुष्यन्ति विकल्पेन भवति। निषन्ति प्रादुष्यन्ति, निष्यात् प्रादुष्यात् इति इमानि रूपाणि तत्र भवन्ति। सम्यक्। ततः षत्व सन्दर्भे कश्चन विशेषः अत्र उक्तः। अस्मिन् सूत्रे असधातुमादाय विशेषचर्चा आसीत्, अतः इदं सर्वमपि अत्र उक्तम्। अन्यानि तु रूपाणि अस्य धातोः अस्माभिः दृष्टानि एव। अधुना अग्रिमं धातुं वयं प्रविशामः, पठामः अग्रिमं धातुं। तत्र व्याख्याता इङ्गितं करोति मृजूषशुद्धाविति। मूले मृजूषशुद्धौ इत्युक्तं। षड्षष्ट्युत्तरसहस्रतमः अयं धातुः भवति मृजूष इति। एवं खलु। तर्हि अत्र उच्यते अग्रे उच्यते ऊदित्वम् इड्विकल्पार्थं। परन्तु ततः अपि पूर्वं कश्चन विशेषः अत्र मम पुस्तके अस्ति, भवतां पुस्तके अपि स्यात् वा न वा। पादटिप्पणिकारः कथयति मृजू इति षकाररहितः पाठः एव बहुत्र उपलभ्यते इति कथयति। नाम मृजू इत्येव दृश्यते अयं धातुः, ऊदित्वेन एव दृश्यते। मृजूष इति षित्करणं, षित्त्वेन अयं धातुः बहुत्र न दृश्यते इति कथयति। अस्तु, अग्रे किं कथयति? सूत्रमेव अस्ति, व्याख्याता कथयति ऊदित्वम् इड्विकल्पार्थम्। अग्रे कथयति षिद्भिदादिभ्योम् इति अनर्थं षित्वं। षिद् अङ् प्रत्ययः भवतु, तदर्थम् अस्य षित्करणमपि विहितम्। अग्रे कथयति वस्तुतस्तु भिदादिगणे मृजाशब्दपाठादेव सिद्धेः इह षित्करणम् अनार्षम् इत्याहुः। नाम षित्करणस्य अत्र अपेक्षा नास्ति, अथवा कथञ्चित् प्रविष्टं
ऋषिणा तु इदंशित्करणं न कृतम् इति कथयन्ति, केचन कथयन्ति इति भावः। अस्तु, अयं विचारः मूले अनुक्तोऽपि अस्माकं कृते व्याख्यात्रा बोधितः विशिष्टः अयं कश्चन विचारः। ततः अधुना अग्रे सूत्रं वर्तते, मृजेर्वृद्धिः इति। इको गुणवृद्धिः इति सूत्रपठनवेलायाम् इति या परिभाषा सा यदा अस्माभिः पठिता आसीत् तदा तत्र इदं सूत्रम् अस्माभिः स्मृतमासीत्, भवन्तः स्मरेयुः, परन्तु अधुना प्रकरणक्रमानुरोधेन पठ्यमानं वर्तते। मृजेः इति षष्ठ्यन्तं भवति पदम्, अवयवषष्ठी यत्र भवति, स्थानषष्ठी नास्ति। वृद्धिः इति प्रथमान्तं भवति। सम्यक्। प्रकृते तदेव अनुवृत्तिविशेषः यः कोऽपि नास्ति, परन्तु इको गुणवृद्धिः इति परिभाषा अत्र उपतिष्ठते। कथयति व्याख्याता, कथयति इको गुणवृद्धिः इति परिभाषया इकः इति उपस्थितं, नाम इकः इत्येतस्य अत्र उपस्थितिरस्ति इति। अग्रे कथयति मृजेः इति अवयवषष्ठी, तदाह मृजेरिको वृद्धिः स्यात् इति मूले द्रष्टव्यम्। मृजेः इकः नाम मृजधातोः यः इक् वर्तते तस्य इकः वृद्धिः स्यात्, नाम वृद्धिर्भवति स्यात् धातुप्रत्यये परे। मृजेः इकः वृद्धिः स्यात् धातुप्रत्यये परे इति अर्थः उक्तः वर्तते। धातुप्रत्यये परे नाम कोऽर्थः? धातोः विहितः यः प्रत्ययः भवति तादृशे प्रत्यये परतः इति भावः। तदेव कथयति व्याख्याता किञ्चित् कथयन्नस्ति, पश्यामः। धातोः स्वरूपग्रहणे तत्प्रत्यये कार्यविज्ञानमिति परिभाषामभिप्रेत्य आह धातुप्रत्यये परे इति भाष्ये एषा काचित् परिभाषा पठ्यते। धातोः स्वरूपग्रहणे तत्प्रत्यये कार्यविज्ञानम् इति। धातुः अत्र गृहीतः एव, कः? मृज इति धातुः अथवा मृजूष इति धातुः। धातोर्विहिते प्रत्यये इत्यर्थः, नाम धातुप्रत्यये परे कोऽर्थः? धातोः विहिते प्रत्यये इत्यर्थः इति भावः। अग्रे कथयति तेन परिमृड्भ्यामित्यत्र न वृद्धिरिति भावः। धातोः विहिते सति यदि उच्यते प्रकृते यः नाम परिमृड्भ्याम् इत्यत्र वृद्धिः न भवति इति। कुतः? यतोहि अत्र धातोः न विहितः वर्तते प्रत्ययः। कः? भ्याम् इति प्रत्ययः धातोः न विहितः वर्तते। यस्मात् विहितः वर्तते भ्याम् इति प्रत्ययः सः न धातुः, सः तु परिमृड् इति कृदन्तशब्दः कश्चन। सम्यक्। अतः अत्र वृद्धिः न भवति। गुणापवादोऽयं नाम गुणः प्राप्तः भवति सार्वधातुकारधातुकयोः। नैव तेन तु इगन्तस्य क्रियते, पुगन्तलघूपधस्य च एवं लघुपधत्वमपि वर्तते खलु अस्य धातोः। अतः अन्यथा अर् इति गुणः भवति स्म, मर्ष्टि इति अनिष्टं रूपं भवति स्म। रूपं तु साधनीयमस्ति मार्ष्टि, अतः तदनिष्टं यथा न स्यात् तदर्थम् अयम् अपवादः कृतः अस्माकं सूत्रकारेण। सम्यक्। एवम् अग्रे अत्र वार्तिकमेकं वर्तते। व्याख्याता इङ्गितं करोति ङित्यजादौ वेष्यते इति मूले उक्तं खलु, ङित्यजादौ वेष्यते इत्यस्ति। ङिति अजादौ, ङिति सप्तम्यन्तम् अजादौ इत्यपि सप्तम्यन्तं वा इति अव्ययम् इष्यते इति क्रियापदम्। नाम तादृशः
ङित् प्रत्ययः यः अजादिः वर्तते सः यदा परतः भवति तदा विकल्पेन इष्यते, नाम एषा वृद्धिः विकल्पेन इष्यते। अतः एव तत्र कथयति व्याख्याता मृजेर्वृद्धिरिति शेषः कथयति। इको गुणवृद्धिः इति सूत्रभाष्ये इदं स्पष्टं। सम्यक् अत्र नाम तत्र एवम् उक्तं वर्तते, अतः ततः अत्र इत्थं कथयन्नस्ति एषः ग्रन्थकारः। सम्यक् अग्रे कथयति व्याख्याता, मूलं प्रति इङ्गितं करोति। व्रश्चेति ष इति मूले उक्तं खलु। व्रश्च इति षः एतेन षकारः भवति। कः अर्थः, को भावः इति चेत् व्याख्याता तदपि कथयति। मृजति इति स्थिते ऋकारस्य वृद्धौ रपरत्वे जकारस्य व्रश्चेति नाम व्रश्चभ्रस्य सृजमृजराजभ्राजस्थानं षः एवं खलु। मृषति ष्टुत्वेन टकारे वृद्धिः अपि जाता खलु। मार्षति ष्टुत्वेन टकारे मार्ष्टि इति रूपमित्यर्थः। इति लटि प्रथमपुरुषस्य एकवचने इदं रूपं भवति। मृष्ट इति तत्र कथयति ङित्वान्न वृद्धिः नापि गुणः इति भावः। षत्वं ष्टुत्वं तु पूर्ववत्। सम्यक् बहुवचने मृजन्ति मार्जन्ति इति रूपद्वयम् एवं खलु। सकर्मकः अयं धातुः भवति। मृजन्ति मार्जन्ति तत्र उक्तं खलु। मृजेः इकः वृद्धिः स्यात् आर्धातुके परे किञ्चित् वार्तिककृता उक्तं खलु। ङित्यजादौ एष्यते, ङिति अजादौ विकल्पेन इष्यते इति भावः। सम्यक् ततः कथयति अग्रे ङित्यजादौ इति वृद्धिविकल्पति भावः। तर्हि प्रथमपुरुषे कथं रूपाणि? मार्ष्टि मृष्टः मृजन्ति मार्जन्ति। मध्यमपुरुषस्य रूपाणि व्याख्याता कथयति मार्क्षि मृष्टः मृष्टः मार्ज्मि मृज्वः मृज्मः इति लट्लकारः। तत्र लिटः रूपं प्रति व्याख्याता इङ्गितं करोति। ममार्चेति मूले उक्तं खलु ममार्च कथयति णलि मृजेर्वृद्धिरिति भावः। अग्रे कथयति अतुसादौ अजादौ किति वृद्धिविकल्पं मत्वा आह ममार्चतुः मम्रजतुः रूपद्वयं भविष्यति। ममार्चतुः मम्रजतुः विकल्पेन वृद्धिः। द्विवचने इति द्विवचने एव, बहुवचने ममार्जुः मम्रुजुः। मध्यमपुरुषस्य एकवचने किं व्याख्याता कथयन्नस्ति किं ममार्जुः ममृजुः इत्यपि ज्ञेयं नाम प्रथमपुरुषे। मध्यमपुरुषस्य एकवचने कथयति विशेषं किम् ऊदित्वात् इड्विकल्पं मृजेर्वृद्धिं च मत्वा आह ममार्जिथ ममार्ष्ठेति एवं खलु रूपद्वयं। तदा स्वरति सूति सूयति धूयोदितो वा इति खलु पठितम्। अतः विकल्पेन इटु भवति। अतः रूपद्वयं ममार्चित ममार्ष्ठ इति थस् प्रत्ययः भवति खलु। थसि परतः तु तदेव षत्वं भवति ष्टुत्वं च भवति ममार्ष्ठ इति रूपं भवति। सम्यक् कथयति इडभावे जस्य व्रश्चेति षः थस्य ष्टुत्वेन ठ इति भावः। द्विवचने ममार्चथुः ममृजथुः। सम्यक् बहुवचने ममार्ज ममृज। मध्यमपुरुषे इमानि रूपाणि सम्पन्नानि। उत्तमपुरुषे एकवचने व्याख्याता कथयति ममार्च ममार्चिव ममृजिव ममार्ज ममार्जिव। ममार्ज इति तु एकवचने ममार्जिव ममृजिव
मृज्व इति रूपत्रयं उत्तमपुरुषस्य द्विवचने। सम्यक्। इट् पक्षे वृद्धेः विकल्पद्वारा च रूपद्वयं किं ममार्जिव ममृजिव। इडभावपक्षे ममृज्व। एवमेव बहुवचने अपि ममार्जिम ममृजिम ममृज्म इति रूपत्रयं सिद्धं भवति इति भावः। अत्र पादटिप्पणीकारः किञ्चित् कथयति किम् केचित्विह क्रादिनियमात् नित्यम् इटमाहुः क्रादिनियमस्य नै वा इत्युभयप्रापितनिषेधनियामकत्वस्वीकारात्। अस्तु भवतु नाम इति लिट् लकारस्य रूपाणि अस्माभिः साधितानि। अग्रे रूपं भवति लकारः भवति लुट् लकारः। अतः व्याख्याता कथयति लुट्याः मार्जिता मार्ष्टा इति। तत्र लुटि तद् इटः पक्षे तद् व्याख्याता अपि कथयन्नस्ति ऊदित्वात् इति तदभावे च मृजेर्वृद्धिः इति भावः। एवं खलु इति भवति। अतः इडभावपक्षे मार्जिता मार्जितारो मार्जितारः मार्जितासि मार्जितास्थः मार्जितास्थ मार्जितास्मि मार्जितास्वः मार्जितास्मः। इडभावपक्षे मार्ष्टा मार्ष्टारो मार्ष्टारः मार्ष्टास्मि मार्ष्टा नैव मार्ष्टासि मार्ष्टास्थः मार्ष्टास्थः मार्ष्टास्मि मार्ष्टास्वः मार्ष्टास्मः इति इमानि रूपाणि। सम्यक्। लृटः रूपद्वयं कथयति व्याख्याता मार्जिष्यति मार्जिष्यति मार्क्ष्यति। तत्र रेफः लुप्तः वर्तते, रेफोऽपि स्थापनीयः उपरि। मार्जिष्यति मार्क्ष्यति इति। तर्हि इटः पक्षे मार्जिष्यति मार्जिष्यतः मार्जिष्यन्ति मार्जिष्यसि मार्जिष्यथः मार्जिष्यथः मार्जिष्यामि मार्जिष्यावः मार्जिष्यामः। इडभावपक्षे मार्क्ष्यति मार्क्ष्यतः मार्क्ष्यन्ति मार्क्ष्यसि मार्क्ष्यथः मार्क्ष्यथः मार्क्ष्यामि मार्क्ष्यावः मार्क्ष्यामः। सम्यक् इति लृटि। ततः अग्रे रूपं प्रदत्तं वर्तते मृड्ढि। क्वथिं रूपम् इदं लोटि मध्यमपुरुषस्य एकवचनस्य रूपं वर्तते। तर्हि प्रथमपुरुषस्य रूपाणि कथम् इति चेत् व्याख्याता कथयति किं कथयति मार्ष्टु ष्टत्वं तदेव षत्वं ष्टुत्वं च भवति। मार्ष्टु मार्ष्टि इति लटि चेत् लोटि मार्ष्टु। मार्ष्टु मृष्टात् तातङ्गः पक्षे मृष्टात् इति कथयति व्याख्याता। द्विवचने मृष्टां बहुवचने मार्जन्तु मृजन्तु विकल्पेन वृद्धिः। एवं खलु। ततः मध्यमपुरुषस्य एकवचनस्य रूपं मृड्ढि इति मूले उक्तं वर्तते। कथयति हेः अपित्वेन ङित्वान्न वृद्धिः पश्चादिना जस्य शः हेर्धिः षत्वेन जस्त्वेन डः धस्य ष्टुत्वेन ढः मृड्ढि इति रूपं सिद्धं भवति। तातङ्गः पक्षे आशिषि मृष्टात् द्विवचने मृष्टं बहुवचने मृष्टा। उत्तमपुरुषे मार्जानि मार्जाव मार्जाम इति इमानि रूपाणि भवन्ति। सम्यक्। अग्रे कथयति लङ्न्याः नाम लङ्लकारे रूपाणि उच्यन्ते। अमार्ट् प्रथमपुरुषस्य एकवचने इदं रूपं भवति किम् अमार्ट् इति। एवं खलु। अतः कथयति तिपि इकारलोपे नाम मृज् तिप् मृज् ति मृज् त् वृद्धौ मार्जत् रपरत्वे तदेव मार्जत् हल्ङ्यामिनां तकारलोपे अमार्ट् इति रूपं हल् अन्याभ्यः दीर्घासु स्मृतं हल् यतो इतश्चित्तेन इकारलोपः भवति। किम् अवशिष्टं मार्ज् इति एव अवशिष्टं। पश्चादिना जस्य शः तस्य जस्तु चर्त्वे इति भावः। अडागमस्तु
भवत्येव। अतः अमार्ट् तदेव चर्त्वविकल्पेन रूपद्वयम् अमार्ट् अमार्ड् इति रूपद्वयम् अत्र बोध्यम्। समीचीनम्। अग्रे कथयति अमृष्टाम् अमार्जन्। द्विवचने अमृष्टाम् इति भवति, बहुवचने रूपद्वयम्। अमार्जन् अमृजन् रूपद्वयं दत्तमस्ति खलु। मध्यमपुरुषस्य एकवचने अपि सिपः हल्ङ्यादनलोपः भवति, अतः रूपे भेदः नास्ति, समानमेव रूपद्वयं भवति। अमार्ट् अमार्ड् द्विवचने अमृष्टं, बहुवचने अमृष्टा। व्याख्यात्रा यद्यपि चर्त्वयुक्तमेव रूपं दत्तं वर्तते, तत्र चर्त्वविकल्पयुक्तं रूपद्वयम् अमार्ट् अमार्ड् अमार्ड् इति डान्तं रूपं न दत्तं वर्तते, परन्तु अस्माभिः अवगन्तव्यं स्वयम्। आम्। ततः मध्यमपुरुषे अपि रूपाणि सिद्धानि खलु। अमार्ट् अमार्ड् अमृष्टम् अमृष्टा। सम्यक्। उत्तमपुरुषे अमार्जम् इति मूलेपि कथयति अमार्जम्। लङः उत्तमपुरुषस्य एकवचने। अमृज्व अमृज्म इति लङ्लकारः भवति। अग्रे कथयति मृज्यात् मृज्यास्तां मृज्यातां मृज्यास्तां नैव मृज्यात् इति मृज्यात् मृज्याताम् इति विधिलिङ्गलकारः रूपाणि। अन्यानि रूपाणि कथं मृज्यात् मृज्यातां मृज्युः मृज्याः मृज्यातं मृज्यात मृज्यां मृज्याव मृज्याम इति। अधुना आशीलिङ्गः लकारं कथयति व्यत्यासं ज्ञापयन् व्याख्याता मृज्यास्तां। तर्हि कथं सर्वाणि रूपाणि मृज्यात् मृज्यास्तां मृज्यासुः मृज्याः मृज्यास्तं मृज्यास्त मृज्यासं मृज्यास्व मृज्यास्म इमानि रूपाणि भवन्ति। सम्यक्। ततः लुङ्लकारे अमार्जीत् अमार्क्षीत् इति रूपद्वयं वर्तते। कथयति ऊदित्वात् इड्विकल्प इति भावः। इड्पक्षे अमार्जिष्टाम् अमार्जिषुः इत्यादि सुगमं। कथं रूपाणि अमार्जीत् अमार्जिष्टाम् अमार्जिषुः अमार्जिः अमार्जिष्टम् अमार्जिष्ट अमार्जिषम् अमार्जिष्व अमार्जिष्म। कथयति अग्रे इडभावपक्षे अमार्ष्टाम् अमार्क्षुः नाम मूले एकं रूपं दत्तं खलु अमार्क्षीत् एकवचनस्य प्रथमपुरुषस्य एकवचनस्य। द्विवचने व्याख्याता कथयन् अस्ति अमार्ष्टां, बहुवचने अमार्क्षुः, मध्यमपुरुषे अमार्क्षीः अमार्ष्टम् अमार्ष्टा, उत्तमपुरुषे कथयति अमार्क्षम् अमार्क्ष्व अमार्क्ष्म इति लुङः रूपाणि। लृङि अपि रूपद्वयं भविष्यति। लिटः तत्र इट्पक्षे कथयति अमार्जिष्यत्। कथं रूपाणि अमार्जिष्यत् अमार्जिष्यताम् अमार्जिष्यन् अमार्जिष्यः अमार्जिष्यतम् अमार्जिष्यत अमार्जिष्यम् अमार्जिष्याव अमार्जिष्याम। इडभावपक्षे अमार्क्षत् अमार्क्षताम् अमार्क्षन् अमार्क्षः अमार्क्षतम् अमार्क्षत अमार्क्षम् अमार्क्ष्याव अमार्क्ष्याम इति इमानि भवन्ति रूपाणि। सम्यक्। ततः अग्रे अस्य एतद्धातुगतः विशेषस्तु सम्पन्नः कः मृजूष इति धातुगतः विशेषस्तु सम्पन्नः। अधुना अग्रे भवति धातुः रुदिर। तत्र मूले उक्तं खलु रुदिर अश्रुविमोचने। तत्र व्याख्याता कथयति रुदिरधातुः इरित् सेट्, अतः लुङि तत्र इरितो वा इति विधानं स्मर्तव्यं स्यात् कदाचित्, पश्यामः। सम्यक्। तत्र अश्रुविमोचनार्थे अयं धातुः भवति। अयं धातुः अकर्मकः अस्ति, सेट् अस्ति।
रुदादिश्च वर्तते। नाम अदादिगणे अवान्तरगणः रुदादिः इतः एव आरभ्यते सः। अतः अत्र सूत्रमुच्यते, कश्चन विशेषः उच्यते। सूत्रं वर्तते व्याख्याता इङ्गितं करोति। रुदादिभ्यः मूले उक्तं रुदादिभ्यः सार्वधातुके इति कथयति। रुदादिभ्यः इति पञ्चम्यन्तं पदं भवति, सार्वधातुके इति च तत्र सप्तम्यन्तं पदं भवति। सम्यक्। तत्र रुद् आदिः येषां ते रुदादयः। सम्यक्, सरलः विग्रहः। सार्वधातुके इत्यत्र सप्तमी विभक्तिः भवति। व्याख्याता कथयति इडबलादेः इत्यनुवृत्तिं मत्वा आह, नाम आर्थधातुकस्येडबलादेः इत्यतः इट् अपि च बलादेः इत्यनुवर्तते इति मत्वा आह बलादेरिति मूले दृष्टते। तत्र रुद् स्वप् श्वस् अन् जक्ष एते सर्वेपि धातवः अग्रे पठिष्यन्ते, क्रमेण अत्रैव पठिष्यन्ते। कति सन्ति? रुद् स्वप् श्वस् अन् जक्ष, 5 सन्ति। एभ्यः वलादेः सार्वधातुकस्य इट् स्यात्। एभ्यः धातुभ्यः वलादिः यः भवति तस्य वलादेः सार्वधातुकस्य इडागमः स्यात्, इडागमः भवति इति। सम्यक्। ततः इदं पठितम्, अतः रूपम् इदानीं साधनीयं। रोदिति इत्यस्ति। रुद् स्वप् इत्येभ्यः वलादेः सार्वधातुः, नाम तादृशः सार्वधातुकः अपेक्षितः यः वलादिः भवति, तस्य इडागमः भवति। अतः रुद् तिप् गुणः, उपद्गुणः, रोद् ति इडागमः, रोद् इति रोदिति इति प्रथमपुरुषस्य एकवचने रूपं भवति। वलादेः सार्वधातुकस्य इति स्मर्तव्यं। द्विवचने रुदितः इति रूपं भवति। व्याख्याता कथयति नित्वान्नगुणः बहुवचनस्यापि रूपं कथयति रुदन्ति। अत्र वलादेः सार्वधातुकः परतः नास्ति। सम्यक्। मध्यमपुरुषस्यापि रूपाणि कथयति रोदिषि, रुदिथः, रुदिथ, रोदिमि, रुदिवः, रुदिमः इति लट्लकारस्य इमानि रूपाणि भवन्ति। लिटः रूपं कथयति व्याख्याता रुरोद रुरुदतुः, बहुवचने रुरुदुः, मध्यमपुरुषे रुरोदिथ रुरुदथुः रुरुद, रुरोद रुरुदिव रुरुदिम इति इमानि रूपाणि भवन्ति। ततः अग्रे लकारः भवति लुट्, तस्य एकं रूपं व्याख्यात्रा प्रदत्तं रोदिता। अन्यानि रूपाणि वयं वदामः। रोदिता, रोदितारौ, रोदितारः, रोदितासि, रोदितास्थः, रोदितास्थ, रोदितास्मि, रोदितास्वः, रोदितास्मः। सम्यक्। तदनन्तरम् अग्रिमः लकारः भवति लृट् लकारः। रोदिष्यति, रोदिष्यतः, रोदिष्यन्ति, रोदिष्यसि, रोदिष्यथः, रोदिष्यथ, रोदिष्यामि, रोदिष्यावः, रोदिष्यामः। सम्यक्। इदानीं लोटि प्रथमपुरुषस्य रूपाणि कथयन्नस्ति व्याख्याता। रोदितु, रुदितात्, रुदितां, रुदन्तु। उत्तमपुरुषस्य चर्चा मूले क्रियमाणा वर्तते, अतः उत्तमपुरुषविषये अधुना व्याख्याता कथयति रुदि हि इति स्थिते। रुदि अर्थात् तत्र इडागमः अपि अस्ति, रुदादिभ्यः सार्वधातुके इत्यनेन। रुदि हि इति स्थिते झल्भ्यो हेर्धिः इति घित्वमाशङ्क्य आह, घित्वस्य शङ्कां कृत्वा आह नाम कथयति, किं कथयति, हौ परत्वादिति कथयति खलु।
हौ परत्वात् इति धित्तुन्न क्षन्तव्य घित्तुम् इति न धित्तुन्न परत्वात् इति सति धित्तं भवति अतः रुदिः इति रूपं भवति कथयति हेः अपित्वेन ङित्वान्त् न लघुपदगुणः इति भावः अतः किं रूपं भवति प्रकृते रुदिः इत्येव रूपं भवति आशिषि रुदितात् द्विवचने रुदितं बहुवचने रुदिता उत्तमपुरुषे रोदानि रोदाव रोदाम इति इमानि रूपाणि भवन्ति सम्यक् इदानीं आम् लोट्लकारः अपि सम्पन्नः रोदानि रोदाव रोदाम इति अग्रे तत्र लङ्लकारः वर्तते तत्र कश्चन विशेषः उच्यमानः वर्तते तदर्थम् अग्रिमं सूत्रम् अधुना अस्माभिः पठनीयं वर्तते तत्र सूत्रं प्रति इङ्गितं करोति व्याख्याता रुदश्च पञ्चभ्यः इत्यस्ति तत्र रुदः इति पञ्चम्यन्तं पदं भवति रुद् इति मूलशब्दः भवति तस्य पञ्चम्यन्ततया रुदः च इति अव्ययं भवति पञ्चभ्यः इति पञ्चमी विभक्तेः नित्यबहुवचनान्तं पदं भवति पञ्चन् इति शब्दः भवति आम् व्याख्याता कथयति नाभ्यस्तस्याचि पितिसार्वधातुके इत्यतः पितिसार्वधातुके इति उतो वृद्धिर्लुकि हलि इत्यतः हलि इति गुणो पृक्ते इत्यतः अपृक्ते इति ब्रुव ईट् इत्यतः ईड् इति च अनुवर्तते एवं खलु ततः कथयति रुद इति पञ्चमी रुद इत्यत्र पञ्चमी विभक्तिः भवति ततः अग्रे कथयति रुदादिभ्यः इति विवक्षितम् इति अभिप्रेत्य सूत्रशेषं पूरयति हले हलादेरित्यादि मूले सूत्रार्थः द्रष्टव्यः हलादेः पितः नाम रुदादिभ्यः हलादेः पितः सार्वधातुकस्य अपृक्तस्य ईट् स्यात् रुदादिभ्यः रुदादयः ये सन्ति पञ्च तेभ्यः परतः यदा पित् भवति कीदृशः पित् हलादिः पित् यदा भवति अपि च सार्वधातुसंज्ञकः भवति तस्य अपि च कीदृशस्य अपृक्तस्य ईट् भवति ईडागमः भवति इति भावः सम्यक् इति इदम् एकं सूत्रं पठितम् अरोदित अरोदत् इत्यादीनि रूपाणि अग्रे साधनीयानि सन्ति अत्र अन्योपि कश्चन विशेषः उच्यमानः वर्तते तदर्थम् अग्रिमं सूत्रम् अत्र पठनीयं साक्षात् अग्रिममेव भवति अड्गार्ग्यकालवयोः इति इत्यस्ति तत्र अट् इति प्रथमान्तं पदं भवति प्रथमाविभक्तेः एकवचनान्तं भवति गार्ग्यकालवयोः गार्ग्यश्च गालवश्च गार्ग्यकालवौ तयोः गार्ग्यकालवयोः इति इदं भवति रूपम् इतरेतरयोगद्वन्द्वः अत्र भवति अत्र किं किम् अनुवर्तते नाभ्यस्तस्याच् इति सार्वधातुके इत्यतः पिति सार्वधातुके इति उतो वृद्धिर्लुकि हलि इत्यतः हलि इति गुणो प्रकृते इत्यतः प्रकृते इति रुदादिभ्यः सार्वधातुके इति च सूत्रम् अनुवर्तते द्वयोः आचार्ययोः अत्र नामग्रहणं कृतं वर्तते गार्ग्यस्य गालवस्य च सम्यक् व्याख्याता कथयति अनयोर्मते रुदहादिभ्यः पञ्चभ्यः परस्य हलादेः पितः सार्वधातुकस्य प्रयुक्तस्य अडागमः स्यात् इति स्पष्टः अर्थः नाम अर्थः स्पष्टः एव अस्ति यतोहि गतसूत्रसमनन्तरमेव इदं सूत्रं वर्तते अनुवृत्त्यादिकं
अत्रापि तथैव सम्बध्यते इति कृत्वा क्लेशः एव नास्ति। अतः अत्र अनयोः मते अडागमः भवति। नाम गतसूत्रेण ईडागमः उक्तः खलु, एतेन अडागमः भवति। अतः विकल्पसिद्धः भवति। अतः द्विविधं रूपम् अत्र भवति। ईटः पक्षे नाम हरादेः पितः सार्वधातुकस्य अपृक्तस्य ईटः पक्षे अरोदीत् इति रूपं भवति। लङ्लकारे एव लङ्लकारविशेषः एषः। सम्यक्। अटः पक्षे नाम तस्य हरादेः पितः सार्वधातुकस्य अपृक्तस्य अडागमः यस्मिन् पक्षे भवति तत्र तु अरोदत् इति रूपद्वयं भवति। सम्यक् इत्यस्ति द्विवचने। आम् अरुदितां बहुवचने अरुदन् इति रूपं भवति। सम्यक् इति प्रथमपुरुषः। मध्यमपुरुषे अरोदीः इति मूले प्रदत्तं व्याख्याता तत्र इङ्गितं कुर्वन् अस्ति। अरोदीरिति अपि च कथयति अरुदितम् अरुदित इत्यपि ज्ञेयम् इत्यस्ति। अरोदीः अरोदः एवमेव। ईटः पक्षे एकवचने मध्यमपुरुषस्य एकवचने ईटः पक्षे अरोदीः, अटः पक्षे अरोदः इति भावः। समीचीनं। ततः अग्रे अरोदम् इत्यस्ति। सम्यक्। तत्र उत्तमपुरुषस्य एकवचनस्य इदं क्रियापदं भवति। अग्रे कथयति अरुदिव अरुदिम इत्यपि ज्ञेयम् इति लङ्लकारस्य कश्चन विशेषः। सम्यक्। अग्रे कश्चन सिद्धान्तः उच्यमानः वर्तते। तत् सिद्धान्तं बोधयितुकामः तत्र व्याख्याता अवतरणिकां निबध्नन् कथयति। पश्यन्तु। ननु लिङ्स्तिपि यासुटं बाधित्वा परत्वात् लिङ्गः तिपि यासुटं बाधित्वा परत्वात् अड्गार्ग्यकालवयोः इति रुदश्च पञ्चभ्यः इति च अडीटौ नाम अट् च ईट् च अडीटौ स्याताम् इत्यत आह प्रकृतिप्रत्ययेति खलु। मूले पश्यन्तु। प्रकृतिप्रत्ययविशेषापेक्षाभ्याम् अडीड्भ्याम् अन्तरङ्गत्वात् यासुट् नाम यासुटः अन्तरङ्गत्वम् अस्ति। सरलतया अत्र अवगन्तव्यं चेत् अन्तरङ्गत्वात् यासुट् प्रवर्तते, बहिरङ्गत्वात् अट् अपि च ईट् इत्युभयमपि निवर्तते इति भावः। एवं खलु। कथयति हलादिपित्सार्वधातुक अपृक्तापेक्षत्वात् च इत्यपि ज्ञेयं। नाम तस्य अपेक्षाः अधिकाः वर्तन्ते। कस्य? ईटः यश्च विधीयते रुदश्च पञ्चभ्यः, अटः च यश्च विधीयते अड्गार्ग्यकालवयोः इत्यनेन च। अतः अन्तरङ्गत्वात् यासुडेव प्रवर्तते। क्व? विधिलिङ् इति भावः। अतः कथं रूपाणि? मूले रुद्यातित्येकं रूपं प्रदत्तं। रुद्यादृद्यास्तां रुद्युः, रुद्याः रुद्यात् क्षन्तव्यः रुद्याः रुद्यातां रुद्युः, रुद्याः रुद्यातं रुद्यात, रुद्यां रुद्यावरुद्याम। लुङि तत्र ततः पूर्वम् आशीलिङ्लकारोऽपि वर्तते खलु। अतः तत्र कथं रूपाणि? अयं सिद्धान्तः तत्रापि उपतिष्ठते। रुद्यात् रुद्यास्तं रुद्यासुः, रुद्याः रुद्यास्तं रुद्यास्त, रुद्यासं रुद्यास्व रुद्यास्म इति इमानि रूपाणि भवन्ति। सम्यक् इति कश्चन विशेषः। अग्रे लुङ्लकारः भवति। कथयति लुङि इरितो वा इत्यङ् पक्षे आह अरुदत्। तर्हि कथं रूपाणि? अरुदत् अरुदताम् अरुदन् अरुदः अरुदतम् अरुदत अरुदम् अरुदाव अरुदाम। सम्यक्। अङ्गभावपक्षे आह अरोदीत् इति। अरोदीत् अरोदिष्टाम् अरोदिषुः अरोदीः अरोदिष्टम् अरोदिष्ट अरोदिषम् अरोदिष्व अरोदिष्म इति लुङि।
व्याख्याता कथयति अस्तिजो वृत्तेति ईट् ऋतः पञ्चभ्यः इति तु नेह प्रवर्तते सिजाव्यवहितत्वात् नाम सिजाव्यवधानं कृतं वर्तते ततः लृङ्लकारे कथं रूपाणि अरोदिष्यत् अरोदिष्यताम् अरोदिष्यन् अरोदिष्यः अरोदिष्यतम् अरोदिष्यत अरोदिष्यम् अरोदिष्याव अरोदिष्याम इति इमानि रूपाणि अत्र अवगन्तव्यानि इति रुदिर इति धातोः विशेषः। अग्रिमं धातुमादाय अग्रिमे पाठे उपस्थिताः भवामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। श्रौत्रार्हन्ति चणैर्ऊण्यैर्महर्षिभिर्हृदिमन्तोष्टुयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्थे कृतास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः एवं च अदादिप्रकरणस्यास्य अस्माकं क्रमे 12 एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।